श्रीराम जय जय राम श्रीराम जय जय राम श्रीराम जय जय राम श्रीराम जय जय राम. श्रीमद् वाल्मीकि रामायण सुंदरकांड पारायण. This is 14th Sharga. Hanuman searching goddess Sita Devi at the place of Ashoka forest called Ashokavana. Is slogans, it is in the slogans, 55 slogans are there in this sargams, that is chapters, 14th chapters. You are all kindly hear this and chanting in within yourself and pray Hanumanji, Sita, Rama. Sadurdarsha Sargah Ashokavanikanveshanam Samuhurdhamivadhyadhva Manasa Sadikam Yada Avapluto Mahadeja Prakaram Dashyaveshmanaha Sadhu Samhrishta Sarvangaha Prakarasto Mahagabihi Pushpidangran Vasantado Dadarsha Vivitandruman Salana Chokan Bhavyam Cha Sambhagam Cha Subishpitan Uddavagan Navakamshya Shrutan Kapimukanapi Atam Ravana Sanchannam Lata Sata Samavrutam Jamukta Ivanarasa Bubluve Vrishavadika Sapravishya Visitram Tam Vihagaigarabhinabhinam Rajadaihi Kanchanachaiva Badabaihi Sarvatovrutam Vihagair Mriganga Sangaicha Visitram Chitraganana Udigaditya Sankasam Dadasha Hanuman Kabihi Prutam Nana Vidair Vrishchaihi Pushpo Bogha Balo Bagaihi Gokilair Bringarajaicha Maddair Nitya Nishevita Pragrishta Manuje Kale Mrigapakshi Samakule Maddabarhina Sankushtam Nanad Vijaganayunam Marghamano Vararoham Rajaputri Manintitam Sugaprasubdan Vihagan Bodaya Masavanaraha Udbada Bindu Jaganaihi Pachaihi Sala Samahata Lata Vitanair Bahubihi Parnaicha Bahubirvrutam Kanchanim Chipchabamekam Dardasha Hanuman Gabihi Aneka Varna Vivita Muha Pushpa Vrishtaya Pushpavakirnaha Susube Hanuman Marudatmajaha Ashogavanika Madhye Yata Pushpamayo Girihi Dishaha Sharva Pratavandam Vrikshashantagadam Gumim Trishtva Sharvani Budani Vasanta Yidime Nire Vrishebhye Patidaihi Pushpairavagirnava Bridagavihe Raraja Vasuta Tatra Pramadeva Vibhushita Tarashvinat Te Taravastarasa Viprakhambida Kusumani Visitrani Mumusuhu Subinadada Nirdoda Bhadrashigara Chirna Pushpa Paladruma Nishibda Vastra Barana Durda Ivabarajita Hanumata Vegavata Gambidaste Nagotama Pushpa Parna Bhalanyasu Mumusu Pushpa Salinaha
विहङ्गसङ्गैर्हीनास्ते सुकन्दमात्राश्रयात्रुमा बभूवरघमा सर्वे मारुदेनेव दुर्दुदा निर्दूदकेशी युवनिर्यदा मृदिता वर्णका निष्पीदसुभसन्दोष्क नखैर्दन्तैश्च विशता तथा लाङ्गूलहस्तैः च शरणाभ्यां च मर्दिता बभूवाशो निवेगा प्रवणद्धवरतापदा महालतानां धामानि व्यदमन्दारुसुगभिः यदा प्रावर्षिः विन्यस्त मेघजालानि मारुतः सतत्र मणिभूमिश्च राजदीच्छ मनोरमाः तदा काञ्चनामीमिच्च ददर्श विसरन् कविः वाभिच्च विविधाकारा पूर्णा परमवारिणा महार्हैर्मणिशोभानैरुपपन्ना सदस्ततः मुक्ता प्रावलसिकता स्फाटिकान्द्रकुटिमाः काञ्चनैश्दरिभिश्चित्रैः धीरजैरुपशोभिताः पुल्लबल्लोद्भल वनोच्चक्रवाघोपगूजिताः नक्यूहरदा सङ्कुष्टा हंससारसनाजिताः दीर्घाभिर्ध्रुमयुग्धाभिः सरित्पिच्च समन्ददः अमृतोपमदोयाभिः शिवामिरुपसंस्थिताः वदाचदैरवददा सन्तानकुसुमावृताः नानाकुल्मावृतवना गरवीरघृतान्तराः तदो अम्बुदर संकासं प्रवर्चरीघरं गिरिं विचित्रकूडं कूडैश्च सर्वतः परिवारितं शिलाग्रहैरवददं नानावृक्षैः समावृतं तदर्श हरिशार्धूणे रम्यं जगति पर्वतं तदर्श शशनगर्धासिमन्नदीं निबिदां गभिः अङ्गानिव समुद्बद्य प्रियस्य पतितां प्रिया जले निबदिताङ्ग्रै च पादभैरूपशोभितां वार्यमाणामिव गृद्धां प्रमदां प्रियबन्धुभिः पुनरावृद्धतोऽयं च तदश्च महागभिः प्रसन्नामिव कान्दस्य कान्दं पुनरुपस्थिता तस्माददूरात् पत्मिन्यो नानाद्विजगणायुताः तदर्श हरिशार्दूलहनुमान् मारुदात्मजः कृत्रिमां दीर्घिगां साभिपूर्णां सीदेन वारिना मणिप्रवरशोभनां मुक्ताशिगतशोभितां विविधैर्मृगसङ्गैः च विचित्रां चित्रगाननां प्रसादैः शुभहिद्रं च निर्मितां विश्वकर्मणा कृत्रिमैः काणमैषाभिः सर्वतः समलङ्कृता ये केचित् पादपास्तत्र पुष्पो भगबलो भगाः विचित्रा संवृता वृक्षा प्रदीप्ता इव शर्वदः पुन्नागः शब्दवर्णा च सम्भगोद्दालकस्तताः सच्छत्राः सविदर्विगाः सर्वे सौवर्णवेदिकाः लताविदनाननय बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं सिंसभावेगां ददर्श हनुमान् कविः वृतां हेमवयिभिस्तु वेदिकाभिः समन्ततः सो अपच्छत् भूमिकामं च पर्ध गर्दप्रशनानि च स्वर्णावृषान् नभरान् ददर्श गिरिसन्निभां देशां द्रुमाणां प्रभया मेरोरिव महाकविः अमन्यत तदा वीरः काञ्चनो अस्मीति वानरः तां काञ्चनैस्तरूगणैर्मारुदेन च वीजितां किङ्किणी च जगदीर्घोषं दृष्ट्वा विस्मयमामद सपुष्पिताग्रां रुचिरां तरुणाङ्गुरपल्लवां तामारुग्यबाहावेगसिंससां भरणसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इदच्छेदच्च दुःखार्दां सम्पदन्तीं चतुर्षया अशोकवणिगाचेयं तृणं रम्या दुरात्मनः सम्भगैश्चन्दनैश्चापि लघुैश्च विभूषिताः इयं च नलिनी रम्या द्विजशङ्खनिषेविता इमं सा राममहिषी ध्रुवमेष्यति जानकी सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगवाशु वनश्यायस्य वीक्षणाः वनमेष्यति सार्येह रामचिन्तानुगर्जिता रामचोखादि
सब्दाब्दा सा देवी वामलोचनाः वनवासे रदा नित्यमेष्यते वनचारिणी वने चरणां सततं नूनं सबृह्यते वराः रामस्य दयिता भार्या जनकस्य सीता सतिः सन्ध्याकालमना श्यामा ध्रुवमेष्यति जानकी नतीं क्षेमां शिवजलां सन्त्यर्धे वरवर्णिनी दश्यात् शाब्जनुरूपे यमचोखवणिका शुभाः स्नुषाया पार्थिवेन्द्रस्य पन्द्या रामस्य श्रीमदः यदि जीवति सा देवी धाराधिपनिबाणनाः आकमिष्यति सावश्यमिवां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणा च तद्दर्श सर्वं सुविष्पिते भद्रकाणे निलीनः इति श्रीमद् रामायणे सुन्दरकाण्डे चतुर्दशसर्गः. Thus Hanuman searching here and there, wherever seeing Janaki is appearing, he is searching here and there. So you are all to think about this Hanuman prayers to be get successful very soon. We'll say all in one chanting. Shri Rama Jaya Rama Jaya Jaya Rama, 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 Shri Rama Jaya Rama Jaya Jaya Rama. This Sundarakandam continues.